रचनानुपपत्तेश्च नानुमानम् इति परमतनिराकरणपरः अयं पादः आरभ्यते। इदानीं साक्षात् परमतनिराकरणायैव अयं पादः। अन्यत्र तु प्रसङ्गात् निराकृतम्, इदानीं साक्षादेव इति विशेषः। तत्र अवतारिका दीयते। यद्यपि इदं वेदान्तवाक्यानाम् ऐदम्पर्यं निरूपयितुं शास्त्रं प्रवृत्तम्। ऐदम्पर्यम् इत्युक्ते तात्पर्यं, तच्छब्दस्थाने इदं शब्दः तावदेव। ऐदम्पर्यं निरूपयितुं शास्त्रं प्रवृत्तं, न तर्कशास्त्रवत् केवलाभिर्युक्तिभिः कञ्चित् सिद्धान्तं साधयितुं दूषयितुं वा प्रवृत्तं। केवलाभिर्युक्तिभिः तर्कशास्त्रे यथा कश्चित् सिद्धान्तः व्यवस्थाप्यते तद्भिन्नं खण्ड्यते, तद्वत् कर्तुम् इदं शास्त्रं न प्रवृत्तं। वेदान्तवाक्यानां तात्पर्यं निरूपयितुमेव प्रवृत्तं। तर्हि किमर्थम् इदानीं परमतनिराकरणम् इति? परमतनिराकरणस्य का प्रसक्तिः इति चेत्, तथापि वेदान्तवाक्यानि व्याचक्षाणैः सम्यक् दर्शनप्रतिपक्षभूतानि साङ्ख्यादिदर्शनानि निराकरणीयानि इति तदर्थः परः पादः प्रवर्तते। तत् प्रतिपक्षभूतत्वादेव साङ्ख्यादिदर्शनानां खण्डनाय यत्नः क्रियते इत्युक्तम्। वेदान्तार्थनिर्णयस्य च सम्यक् दर्शनार्थत्वात् तन्निर्णयेन स्वपक्षस्थापनं प्रथमं कृतं। तद्हि अभ्यर्हितं परपक्षप्रत्याख्यानात् इति। पश्यन्तु, परपक्षं निराकृत्य प्रथमं परपक्षं निराकृत्य अनन्तरं खलु स्वमतव्यवस्थापनं। तर्हि इदं सर्वम् आदौ कर्तव्यम् इति चेत् तथा न। वेदान्तवाक्यतात्पर्यनिर्णयः एव अभ्यर्हितः, तदर्थं सः आदौ कृतः। ततः परं परपक्षनिराकरणाय यत्नः क्रियते। इदानीम् एतदुपरि पुनः शङ्का। ननु मुमुक्षूणां मोक्षसाधनत्वेन सम्यक् दर्शननिरूपणाय स्वपक्षस्थापनमेव केवलं कर्तुं युक्तं किं परपक्षनिराकरणेन परद्वेषकरेण इति। परपक्षनिराकरणे कृते तेषां द्वेषो भवति। किमर्थं? स्वपक्षस्थापनं कृतं चेत् पर्याप्तं, तद्व्यतिरिक्तं न स्वीकर्तव्यम् इति स्वयमेव अस्माभिः अवगन्तुं शक्यते खलु। तर्हि मुमुक्षूणां मोक्षसाधनत्वेन सम्यक् दर्शननिर्णयाय स्वपक्षस्थापनमेव केवलं कर्तुं युक्तं किं परपक्षनिराकरणेन परद्वेषकरणेन इति। बाढम् एवं तथापि महाजनपरिगृहीतानि महान्ति साङ्ख्यादितन्त्राणि सम्यक्दर्शनापदेशेन प्रवृत्तानि। सम्यक्दर्शन अपदेशेन इत्युक्ते सम्यक्दर्शनम् एव इदम् इति प्रतिज्ञां कृत्वा प्रवृत्तानि। उपलभ्य दृष्ट्वा भवेत् केषाञ्चित् मन्दमतीनां एतान्यपि सम्यक्दर्शनाय उपादेयानि इति अपेक्षा। मन्दमतयः तथा चिन्तयन्ति, ओ इदमपि सम्यक्दर्शनमेव इति, मोक्षाय इदमपि उपादेयम् इति चिन्तयेयुः। तथा युक्तिगाढत्वसम्भवेन सर्वज्ञभाषितत्वाच्च श्रद्धा च तेषु तदपि स्यात्। तत्र अनेकाः युक्तिः प्रदर्शयन्ति ते साङ्ख्यादयः इति कृत्वा, तत्र तर्हि ते भवन्तस्तु केवलं वाक्यमादाय वदन्ति, ते सम्यक् युक्तिमादाय समर्थयन्ति इति मत्वा तेषु श्रद्धाविशेषः स्यात् इति उपपादनाय प्रयत्यते इति। तदसारताम् उपपादयतु। युक्तिः इति भवता यत् चिन्त्यते तत् वस्तुतः युक्तिर्न, किन्तु युक्तिरपि नास्ति, युक्त्याभास एव सः। वयं तु लोकदृष्टिम् अनुसृत्य शास्त्रं व्यवस्थापयामः इत्युक्ते युक्तिर्नाम सा खलु लोकदृष्ट्यनुसारिणी अनुसारिणः नियमाः। तदपि तथा नास्ति इति उपपादनाय प्रयत्यते इति। अत्र माध्वाः एकं वाक्यं वदन्ति, यावत् परपक्षं न निराकृतं तावत् स्वमतम् अप्रतिष्ठितं भवति, यावत् परमतं न निराकृतं यावत् परमतं न निराक्रियते तावत् स्वमतम् अप्रतिष्ठितं भवति इति वदन्ति।
परमतस्य निराकरणं न कृतं चेत् स्वमतस्य प्रतिष्ठा न भवति इति उच्यते। इदम् अस्माभिः इदं न उक्तम् इदानीम् अत्र भगवत्पादैः इदानीं किमुक्तं स्वमतम् अप्रतिष्ठितं भवति इति नोक्तं। यतोहि तथा यदि उच्येत तर्हि स्वमतं प्रतिष्ठितमेव किमपि नास्ति, खण्डितमेव भवति। स्वमते स्थापिते परमतं खण्डितमेव भवति। तथापि विशिष्य परमतं यदि न निराक्रियेत तर्हि मन्दमतीनां भ्रमो भवति तावदेव। मन्दमतीनाम् अनुग्रहाय इदानीं परमते दोषाः प्रदर्श्यन्ते तावदेव, न तु तात्पर्येण इत्येव उक्तं। न तु स्वमतस्य प्रतिष्ठा न भवति इति भयात्। यदि स्वमतस्य प्रतिष्ठां कर्तुं परमतं यद्यत् परमतम् आगच्छति तत् निराकरणीयमेव भवति तर्हि कदापि न समाप्यते, कदापि स्वमतप्रतिष्ठा नैव स्यात्। यदा कश्चित् तु उन्मत्तः किञ्चित् किमपि अन्यत् मतान्तरं वदन्नेव भवति अग्रे कालान्तरेपि। यत्कश्चित् यत्किञ्चित् वदेदेव तत् सर्वं निराकृत्यैव इदं प्रतिष्ठापनीयम् इत्युक्ते कदापि अस्य प्रतिष्ठा न भवति इत्येव एकम्। अपि च यदि इदं स्वमतं स्यात् कस्यचित् तर्हि अस्माकं महान् भारो वर्तते। तत् मया एव व्यवस्थापनीयं, मया एव खलु उक्तं। मम कपोलकल्पितं किमपि स्यात् चेत् मया एव तत् संरक्षणीयम्, अन्य कोऽपि तस्य रक्षिता न भवति। इदं तु शङ्करभगवत्पादानां मतं न, तैः आनीतं मतम् इति नास्ति, अनादिसम्प्रदायसिद्धं तैः अनूदितं तावदेव। तस्मात् तत्र तत् प्रतिष्ठितमेव, प्रागेव प्रतिष्ठितं। प्रतिष्ठापनप्रकारः उक्तः, सोऽपि प्रकारः प्रागेव सिद्धः, सः अनूद्य प्रदर्शितः, सम्यक् लिखितः तावदेव। तस्मात् तस्य प्रतिष्ठां कर्तुम् इति न, यदि केचित् अन्यथा चिन्तयेयुः तेषां तथाविधं चिन्तनं मास्तु इति तावन्मात्रेण परमतनिराकरणे प्रवृत्ताः वयम् इति। ननु ईक्षतेर्नाशब्दं कामाच्च नानुमानापेक्षा एतेन सर्वे व्याख्याताः इति च पूर्वत्रापि साङ्ख्यादिपक्षप्रतिक्षेपकृतः, बहुत्र साङ्ख्यादिपक्षप्रतिक्षेपकृतः। सर्वज्ञं तदेव पूर्वमेव उक्तं खलु, कपिलः सर्वज्ञः इति प्रसिद्धिरस्ति। सर्वज्ञेन उक्तमिदं स्मृत्यनवकाशदोषप्रसङ्गादित्यत्र उक्तं। सर्वज्ञेन उक्तमिदं दर्शनं, तस्मात् सर्वैरुपादेयम् एवम् उक्तं खलु तदेव। तर्हि इदानीं पूर्वमेव इदं प्रतिक्षेपः बहुवारं कृतः किल, किं पुनः कृतकरणेन, कृतस्य पुनःकरणेन किं प्रयोजनं तदुच्यते। साङ्ख्यादयः स्वपक्षस्थापनाय उदाहृत्य स्वपक्षानुगुण्येनैव योजयन्तो व्याचक्षते। तेषां यत् व्याख्यानं तद्व्याख्यानाभासं न सम्यक् व्याख्यानम् इत्येतत् पूर्वं कृतम्, इदमेव पूर्वं निरूपितमस्ति। इह तु वाक्यनिरपेक्षः स्वतन्त्रयुक्तिप्रतिषेधः क्रियते इति विशेषः। स्वतन्त्रतया युक्त्या एव तैरुच्यमाना युक्तिः निराक्रियते इति अत्र विशेषो वर्तते। तत्र साङ्ख्याः मन्यन्ते, इदानीं परमत अनुवादः। साङ्ख्याः मन्यन्ते यथा घटशरावादयः भेदाः मृदात्मना अन्वीयमानाः मृदात्मकसामान्यपूर्वकाः लोके दृष्टाः, तथा सर्वे एव बाह्य आध्यात्मिकाः भेदाः सुखदुःखमोहात्मतया अन्वीयमानाः सुखदुःखमोहात्मकसामान्यपूर्वकाः भवितुमर्हन्ति। अनुमानं यत्तत् सुखदुःखमोहात्मकं सामान्यं तत् त्रिगुणं प्रधानं, मृद्वत् अचेतनं चेतनस्य पुरुषस्य अर्थं साधयितुं स्वभावेनैव विचित्रेण विकारात्मना विवर्तते इति। प्रवर्तते इत्यस्ति वा? अस्तु, विवर्तते इति परिणमते इत्यर्थः। परिणमते किमुक्तम् अनेन इत्युक्ते यथा घटशरावादयः मृदात्मना अन्विताः इति कृत्वा मृदात्मकं किञ्चित् सामान्यं नाम घटादयः तस्य भेदाः, भेदानां परिमाणात् समन्वयात् शक्तितः प्रवृत्तेश्च
कारणकार्यविभागाद् अविभागाद् वैश्वरूप्यस्य इति साङ्ख्यकारिका वर्तते। अयमेव आशयः तत्र भेदानां परिमाणाद् इत्यनेन उक्तः विषयः अत्र इदानीं सूचितः। भेदाः नाम कार्यविशेषाः। एकं मृत्पिण्डम् अनेकघटात्मना परिणमते इत्युक्ते तत् यस्य मृत्पिण्डस्य इमे परिणामाः समुत्पन्नाः तत् मृत्पिण्डं सामान्यशब्देन इदानीम् उक्तं। किञ्चित् सामान्यपूर्वकं भवति। सामान्यं नाम जातिः इति न, उपादानं तस्य अनेककार्यात्मना परिणममानम् एकं मूलभूतं वस्तु इदं सामान्यम् इत्युक्तं। यथा घटशरावादयो भेदाः, भेदाः नाम कार्यविशेषाः मृदात्मना अन्वीयमानाः, मृदात्मकसामान्यपूर्वकाः। मृदिति सामान्यं, सामान्यमिति सर्वत्र अन्वितत्वात् सामान्यम् इत्युच्यते। सर्वत्र कार्येषु अन्वितं खलु, अन्वितः यः मूलपदार्थः तदेव सामान्यं। तादृशसामान्यपूर्वकाः लोके दृष्टाः। तथा सर्वे एव बाह्य आध्यात्मिकाः भेदाः, बाह्याः लोके विद्यमानाः आध्यात्मिकाः अन्तःकरणवृत्तयो वा एते सर्वे कार्यपदार्थाः कीदृशाः भवन्ति? सुखदुःखमोहात्मतया अन्वीयमानाः, सुखदुःखमोहात्मकसामान्यपूर्वकाः भवितुमर्हन्ति। एतेषां बाह्यानाम् आन्तरिकाणां च पदार्थानां सुखजनकत्वं, दुःखजनकत्वं, मोहजनकत्वम् इति त्रेधा वर्तते। कञ्चित् प्रति सुखं जनयति, कञ्चित् प्रति स एव पदार्थः दुःखं जनयति, कञ्चित् प्रति मोहं जनयति इत्येवं रीत्या लोके व्यवहारः वर्तते। तदादाय न लोके व्यवहारः इति न, लोके दृष्ट्वा साङ्ख्यानां व्यवहारो वर्तते। तदादाय इदमुक्तं सुखदुःखमोहात्मतया अन्वीयमानाः। अतः किं ज्ञातव्यं? सुखदुःखमोहात्मकसामान्यपूर्वकाः इति। तर्हि सुखदुःखमोहात्मकं किञ्चित् वस्तु, सत्वरजस्तमोगुणात्मकं वस्तु तत्र मूलकारणं वर्तते। यत्तत् सुखदुःखमोहात्मकं सामान्यं तत् त्रिगुणं प्रधानम् इति तस्य नामकरणं क्रियते। आरम्भे यदुक्तं तदेव पुनः पुनः अनूद्यते खण्डनाय। एवं तदेव कारणपूर्वकम् इति तत्रापि अनुमानमुक्तं तदेव। अतः मृद्वत् अचेतनं चेतनस्य पुरुषार्थं साधयितुं स्वभावेनैव विचित्रेण विकारात्मना विवर्तते, परिणमते अथवा प्रवर्तते इति। तथा परिणामवादिभिरपि लिङ्गैः तदेव प्रधानं किमुक्तं परिमाणादिभिरपि लिङ्गैः तदेव प्रधानम् अनुमीमते। परिमाणं मया उक्तं खलु, भेदानां परिमाणात् समन्वयात् शक्तितः प्रवृत्तेश्च कारणकार्यविभागात् अविभागात् वैश्वरूप्यस्य इति साङ्ख्यकारिका अस्ति। एतैरपि लिङ्गैः कारणमस्ति अव्यक्तम् इति साध्यते। कारणम् अव्यक्तम् इति किञ्चिदस्ति इत्यस्य साधकानि अनुमानानि अत्र उक्तानि भवन्ति। आम्, अल्पपरिमाणकं वस्तु महापरिमाणकवस्तुमूलकं न तार्किकाणां विपरीतं। तार्किकाणां विपरीतम्। अवयवस्य परिमाणं न्यूनम्, अवयविनः परिमाणम् अधिकम्। अनेन विपरीतम् उच्यते। कार्याणां परिमाणं न्यूनं। तत् कथम्? एकं मृत्पिण्डम् आदाय भवता 10 घटाः कृताः। मृत्पिण्डस्तु एतावान् वर्तते, घटास्तु एतावन्तेव भवन्ति। एवं रीत्या कल्पनं। परिणामवादे तथैव। न तत्र अङ्कुरः इति स्थूलरूपं यत् पूर्णं दृश्यते तस्य साक्षात् उपादानमिति न व्यवहारः। अव्यवहितोत्तरं जायमानं यत् तावदेव। तत्रापि अधिकमस्ति इति वा? अस्ति, अस्तु। सर्वत्र एवं न क्रियते। यत्र तथा अस्ति तत्र तथा अस्तु। इदानीं केवलं घटदृष्टान्तमादाय उक्तं तावदेव। सर्वत्र तथा न, यत्र एवं दृश्यते तत्र तथा अनुमीयताम्। यत्र एकस्मात् कारणात् तत्र वस्तुगत्या विचारणीयम्। एतत् सर्वम् आपाततः उच्यते इत्येव। यतोहि एकं मृत्पिण्डं स्वीकृत्य भवता 10 घटाः कृताः इति मन्यन्ताम्। इदानीं
सः समग्रोऽपि मृत्पिण्डः दशघटानाम् उपादानं न तस्य यः एकदेशः एवं खलु नास्ति समग्रोऽपि मृत्पिण्डः न दशघटानाम् उपादानं तस्य यः एकदेशः एतद्घटाकारेण परिणमते स एव एकदेशः उपादानं तत् सम्बध्यमानाः कारणत्वेन सम्बध्यमानाः कार्यत्वेन सम्बध्यमानाः मृदादयः नाम तादात्म्येन सम्बध्यमानाः इति तादात्म्येन सम्बध्यमानाः इति स्वीक्रियतां तदा क्लेशो नास्ति सत्यं तथैव विवक्षितं तादात्म्येन मृदा घटेन घटादिना सम्बध्यमानाः मृदादयः एवं वा न मृदा सम्बध्यमानाः घटशरावादयः पक्षीकृताः सुखदुःखमोहजनकाः सुखदुःखमोहात्मतया इत्यस्ति तेषां मतं तथैव तत् निराक्रियते सुखदुःखमोहात्मकत्वं किमर्थं वक्तव्यं सुखदुःखमोहजनकत्वमस्तु सुखदुःखमोहात्मकत्वं नाम सुखत्वं वक्तव्यं सुखात्मकत्वं नाम सुखत्वमेव कश्चित् पदार्थः सुखं जनयति चेत् तत्र सुखत्वम् अस्ति इति वक्तव्यं वा न वक्तव्यं खलु परन्तु अनुमानम् एवमेव अस्ति साङ्ख्यानां पश्यामः तत्र विषये किञ्चित् तेषामपि आशयं स्पष्टीकर्तुं यत्नं कुर्मः तत् सर्वथा स्पष्टीकर्तुं न शक्यते यतोहि सः दुष्टपक्षः इति कृत्वा तावदेव निरूपयितुं शक्यते पश्यामः अत्र वदामः यदि दृष्टान्तबलेन एतन्निरूप्येत न अचेतनं लोके चेतन अनधिष्ठितं स्वतन्त्रं किञ्चित् विशिष्टपुरुषार्थनिर्वर्तनसमर्थान् विकारान् विरचयत् दृष्टम् पश्यन्तु एतद् दृष्टान्तबलेन यदि भवता निरूप्यते तर्हि कथं निरूपणीयं यदि दृष्टान्तबलेन एतन् निरूप्येत तर्हि न अचेतनं लोके चेतन अनधिष्ठितं पश्यन्तु लोके लोकरीत्या खलु भवता सिद्धान्तः व्यवस्थाप्यते लोकरीत्या चेत् कथं वक्तव्यम् आसीत् भवता केनचित् चेतनेन नियन्त्रितम् इदं सर्वम् इति वक्तव्यं यतोहि लोके गृहादीनां निर्माणाय चेतनव्यापाररहिताः मृत्तिकादयः स्वयमेव प्रवर्तन्ते वा एवं लोके न दृश्यते इष्टकादयः स्वयमेव गृहनिर्माणाय न प्रवर्तन्ते तर्हि न अचेतनं लोके चेतन अनधिष्ठितं स्वतन्त्रं किञ्चित् विशिष्टपुरुषार्थनिर्वर्तनसमर्थान् विकारान् विरचयत् दृष्टं नैव दृष्टं यथा कथञ्चित् परिणामस्तु लोके दृष्टः स्यात् पश्यतु यथा कथञ्चित् परिणामस्तु लोके दृष्टः स्यात् परन्तु किञ्चित् विशिष्टपुरुषार्थनिर्वर्तनसमर्थान् विकारान् भोगविशेषोपयोगिनः विकारान् स्रष्टुं स्वयमेव प्रवर्तन्ते इति नैव दृष्टम् तद्विशेषणम् आवश्यकं यतोहि कश्चित् परिणामस्तु स्वयमेव स्थापितं चेत् दधि परिणमते इत्युक्तं क्षीरं परिणमते परन्तु विशिष्टपुरुषार्थनिर्वर्तनसमर्थपरिणामस्तु न भवति तादृशान् विकारान् विरचयत् नैव दृष्टं गेहप्रासाद शयन आसन विहार भूम्यादयो हि लोके प्रज्ञावद्भिः शिल्पिभिः यथाकालं सुखदुःखप्राप्तिपरिहारयोग्याः रचिताः दृश्यन्ते सुखप्राप्तियोग्याः दुःखप्राप्तियोग्याश्च तैस्तैः रचिताः दृश्यन्ते
प्राप्तिरस्तु इत्येव रचयन्ति इति नोच्यते तदपि कुर्वन्ति केचित् तदपि कुर्वन्ति अन्यान् पीडयितुं कुर्वन्ति खलु कार्याणि कुर्वन्ति अथवा यदृच्छया सुखप्राप्त्यर्थं कृतमपि कदाचित् दुःखप्राप्त्यर्थं भविष्यति सर्वं लोके दृश्यते सर्वथापि कश्चित् चेतनः तत्र व्याप्रियते तथा इदं जगदखिलं पृथिव्यादि नाना कर्मफलोपभोगयोग्यं बाह्यम् आध्यात्मिकञ्च शरीरादि जात्यन्वितं प्रतिनियतावयवं प्रतिनियतावयव विन्यासम् अनेककर्मफल अनुभवाधिष्ठानं दृश्यमानं प्रज्ञावद्भिः संभाविततमैः शिल्पिभिर्मनसाप्यालोचयितुम् अशक्यं सत् कथम् अचेतनं प्रधानं रचयेत् अयं तु विषयः जन्माद्यधिकरणे एव उक्तः एवं बाह्यम् आध्यात्मिकञ्च इदं जगत् सामान्यै तत्र एकः शब्दः अस्ति अत्र संभाविततमैः शिल्पिभिः अत्यन्तं निपुणैः इत्यर्थः अत्यन्तं निपुणैरपि शिल्पिभिः कर्तुं न शक्यते इति प्रतीयते लौकिकैः लोके विद्यमानैः एतावत्पर्यन्तं विज्ञानशास्त्रं प्रवृद्धं चेदपि एतादृशमेकं शरीरं बहिः कर्तुं न शक्यते खलु तेषां सामर्थ्यं न आगतं किमपि एतत्तुल्यं वा न एतत्तुल्यं यन्त्रमनुष्योपि एतत् सर्वथा एतत्तुल्यो न तत्र काचन व्यवस्था कृता तदनुसारेण सः प्रवर्तते तावदेव स्वकीय इदं नास्ति एवञ्च एतत् कर्तुं न शक्यते इति स्थिते कथं नाम चेतनैरपि कर्तुं न शक्यं तथाविधानि कार्याणि यदा अत्र उपलभ्यन्ते तदा अचेतनं स्वयमेव परिणतम् इति कथं कल्पयितुं शक्यते इत्युक्ते कल्प्यते चेत् लोकदृष्ट्यनुसारेण कल्पितम् इति न स्यात् तावदेव इदं जगदखिलं पृथिव्यादि नानाकर्मफल उपभोगयोग्यं बाह्यम् आध्यात्मिकञ्च शरीरादि नानाजात्यन्वितं प्रतिनियतावयवविन्यासं तत्तदुपयोगाय कृतैः अवयवैः विन्यस्तं प्रतिनियत अवयवविन्यासं वर्तन्ते खलु एकरूपाः अपि न भवन्ति एवं रीत्या विद्यमानम् अनेककर्मफल अनुभव अधिष्ठानं शरीरं दृश्यमानं प्रज्ञावद्भिः संभाविततमैः शिल्पिभिर्मनसाप्यालोचयितुम् अशक्यं सत् कथम् अचेतनं प्रधानं रचयेत् लोष्टपाषाणादिषु अदृष्टत्वात् लोष्टपाषाणादिषु तथाविध सामर्थ्यस्य अदृष्टत्वात् तदेव खलु अचेतनस्य उदाहरणं मृदादिष्वपि कुम्भकाराद्यधिष्ठितेषु आकारा रचना दृश्यते कुम्भकाराधिष्ठितेषु सत्स्वेव कुम्भकारः कश्चित् तत्र भवेत् तदा विशिष्टाकारा रचना दृश्यते तद्वत् प्रधानस्यापि चेतनान्तराधिष्ठितत्वप्रसङ्गः केनचित् चेतनेन ईश्वरेण अधिष्ठितमेव अचेतनप्रधानं कार्यं करिष्यति इति अवश्यं वक्तव्यं तर्हि भवन्मतविरोधः न च मृदाद्युपादानस्वरूपव्यपाश्रयेणैव धर्मेण मूलकारणम् अवधारणीयं न बाह्यकुम्भकारादिव्यपाश्रयेण इति किञ्चित् नियामकमस्ति तत्र भवता अचेतनप्रधानस्य अनुमानं कथं कृतम् इत्युक्ते मृदादिदृष्टान्तम् आदाय कृतं मया ईश्वरस्य अनुमानं कथं क्रियते कुम्भकारं दृष्टान्तीकृत्य क्रियते एवञ्च मृदादीन् दृष्टान्तीकृत्यैव किञ्चित् अनुमेयमिति नियमः अस्ति वा कुम्भकारं दृष्टान्तीकृत्य किमपि न अनुमेयं वा इति तर्हि कुम्भकारं दृष्टान्तीकृत्यापि कश्चित् चेतनः अनुमीयतां परमेश्वरसिद्ध्यति इति तद् न कर्तव्यम् इति किमपि नियामकमस्ति वा न च एवं सति किञ्चित् विरुध्यते तथा क्रियमाणे ईश्वरानुमाने ईश्वरोपि यदि अनुमीयते तर्हि किमपि विरुध्यते वा न विरुध्यते न विरुध्यते इत्येतावन्मात्रं न प्रत्युत श्रुतिरनुगृह्यते चेतनकारणसमर्पणात् श्रुत्युक्तसिद्धान्तः अनुगृहीतो भवति अतः रचनानुपपत्तेश्च हेतोः न अचेतनं जगत्कारणम् अनुमातव्यं भवति सूत्रव्याख्यानं रचनानुपपत्तेश्च नानुमानं रचनानुपपत्तेः इत्युक्ते
सृष्टिः रचनाशब्देन जगत्सृष्टिः सृष्ट्यनुपपत्तेः न अनुमानम् अनुमानं नाम अचेतनप्रधानम् इत्यर्थः अनुमानेन सिद्ध्यत् अचेतनप्रधानं न जगत्कारणं न जगत्कारणम् इति योजनीयं कुतः तेन जगत्कारणत्वं न भवति तस्य स्वतन्त्रस्य तावदेव अतः रचनानुपपत्तेश्च हेतोर्न अचेतनं जगत्कारणम् अनुमातव्यं भवति अन्वयात् अन्वयाद्यनुपपत्तेश्च इति च शब्देन हेतोरसिद्धिं समुच्चिनोति च इति शब्दः अस्ति रचनानुपपत्तेश्च इति च शब्देन किं क्रियते स्वरूपासिद्धिः भवदीय अनुमाने स्वरूपासिद्धिर्भवति इति उच्यते न हि बाह्याध्यात्मिकानां भेदानां सुखदुःखमोहात्मकतया अन्वयः उपपद्यते मोहजनकतया अन्वयः उपपद्यते सुखदुःखमोहजनकत्वात् इति हेतुः कर्तव्यं सुखदुःखमोह आत्मकत्वात् इति हेतुकरणे स्वरूपासिद्धिरेव मया नाङ्गीक्रियते तेषां सुखदुःखमोह आत्मकत्वम् अस्तु सुखदुःखमोहजनकत्वमेव हेतुः क्रियताम् इत्युक्ते भवताम् अपेक्षितं न सिद्ध्यति इति तस्य किम् अपेक्षते सुखदुःखमोहात्मकस्य अत एव सत्वरजस्तमो गुणात्मकस्य अचेतनप्रधानस्य सिद्धिरपेक्षते एतत्तु न स्यात् परन्तु मां प्रति एवं प्रयोगे मम स्वरूपासिद्धिरेव सुखदुःखमोहजनकत्वमेव तत्र अस्ति न तु मोहात्मकत्वं न हि बाह्याध्यात्मिकानां भेदानां सुखदुःखमोहात्मकतया अन्वयः उपपद्यते सुखादीनां च आन्तरत्वप्रतीतेः सुखम् अत्र खलु अस्ति बहिरस्ति वा तत् सुखं जनयतु परन्तु तदेव सुखम् इति केनापि उच्यते वा लोकव्यवहारस्तु गौणः शैत्यं मम सुखं शैत्यं मम सुखम् इति उष्णतापतप्तः कदाचित् वदेत् सुखजनकम् इत्यर्थः तदादाय तथैव अनुमानं क्रियते वा शैत्यं सुखात्मकम् इति सुखम् अन्तः वर्तते सुखादीनां च आन्तरत्वप्रतीतेः शब्दादीनां च अतद्रूपत्वप्रतीतेः शब्दादीनां च अतद्रूपत्वं सुखादिरूपत्वं नास्ति असुखरूपत्वं सुखरूपत्वं न प्रतीयते तन् निमित्तत्वप्रतीतेश्च केवलं सुखं प्रति निमित्तम् इति प्रतीयते अयं शब्दः सुखजनकः सुखात्मकः इति प्रतीयते वा न प्रतीयते शब्दाद्यविशेषेपि न भावनाविशेषात् सुखादिविशेषोपलब्धे शब्दाद्यविशेषेपि च भावनाविशेषात् सुखादिविशेषोपलब्धेः पश्यन्तु कोऽपि शब्दो नास्ति रसो नास्ति गन्धो नास्ति किमपि नास्ति चेदपि भावनाविशेषेणापि सुखम् अनुभूयते लोके एवं भावयन्तः सुखम् अनुभवन्ति तर्हि विषयं विनापि सुखानुभूतिः दृश्यते तत् तद्भावनावता विषयजनकत्वं नास्ति तत्र विषयस्य विषयविधया जनकत्वं नास्ति इति विषयम् अनुपलभ्यापि विषयसन्निकर्षं विनापि तदालोच्य सुखम् अनुभवति इति वर्तते लोके जनकता नास्ति विद्यमानत्वेन अपेक्षा नास्ति पूर्वमासीत् इदानीं तदालोच्य अहं सुखं प्राप्नोमि इत्युक्ते एवमपि लोके दृश्यते तथा परिमितानां भेदानां मूलाङ्कुरादीनां संसर्गपूर्वकत्वं दृष्ट्वा बाह्याध्यात्मिकानां भेदानां परिमितत्वात् संसर्गपूर्वकत्वम् अनुमिमानस्य सत्वरजस्तमो तमसामपि संसर्गपूर्वकत्वप्रसङ्गः परिमितत्वाविशेषात् इत्यस्ति संसर्गपूर्वकत्वम् इत्येकः शब्दः अन्यसम्बन्धपूर्वकत्वं परिमितानां भेदानाम् इदं किमर्थम् अनुमानं प्रयोक्तव्यम् एकं क्षणं बुद्ध्यादीनां परिमितत्वेन संसर्गपूर्वकत्वसिद्धौ संसृष्टान्यनेकानि सत्वरजस्तमांसि सिद्ध्यन्ति इति अन्यसंसृष्टान्येव कार्यं जनयन्ति इति कृत्वा सत्वगुणस्य रजोगुणसंसर्गः तमोगुणसंसर्गः अन्यसंसृष्टान्येव सत्वादीनि कार्यजनकानि भवन्ति सत्वादयो गुणाः कार्यजनकाः भवन्ति इत्येवम् अन्यसंसृष्टानां गुणानां सिद्धिः भवति इति निरूपणं
तदेव उच्यते तथा परिमितानां भेदानां मूल अङ्कुरादीनां संसर्गपूर्वकत्वं दृष्ट्वा अन्यसंसर्गेणैव कार्यजनकत्वं दृष्ट्वा बाह्याध्यात्मिकानां भेदानां परिमितत्वात् संसर्गपूर्वकत्वम् अनुमिमानस्य एवं यः अनुमानं करोति तस्य किं भवति सत्त्वरजस्तमसामपि संसर्गपूर्वकत्वप्रसङ्गः परिमितत्वाविशेषात् इति प्रसङ्गः इत्युक्ते तर्हि इदानीम् आपत्तिः खलु दत्ता न अनादित्वं न भज्यते अनादिकालात् अन्यसंसर्गेणैव तिष्ठन्ति इति पुनः पश्यामि क्षणं अत्र किञ्चित् रत्नप्रभां पठित्वा वदामि अवगतं भवता उक्तं सम्यगेव अन्यकारणजन्यत्वं वक्तव्यं भवति परिच्छिन्नत्वमिति तदेव परिच्छिन्नपरिमाणवत्वं परिमितत्वं कार्याणां परिच्छिन्नपरिमाणवत्वं दृष्ट्वा अपरिच्छिन्नं किञ्चित् कारणम् अन्यसंसर्गेण कार्यजनकम् इति दृश्यते इति तर्हि किञ्चित् रत्नप्रभां पठामि बुद्ध्यादीनां परिमितत्वेन संसर्गपूर्वकत्वसिद्धौ संसृष्टान्यनेकानि सत्त्वरजस्तमांसि सिद्ध्यन्ति एकस्मिन् संसर्गासम्भवात् न ब्रह्मसिद्धिः इति सांख्यस्य भावः ब्रह्मस्तु अद्वितीयं तन्न सिद्ध्यति अन्यसंसर्गेण कार्यजनकमेव किञ्चित् कारणान्तरं सिद्ध्यति अन्यसंसर्गेण कार्यजनकं किञ्चित् कारणान्तरं सिद्ध्यति इति वक्तव्यं तथा च बुद्ध्यादीनाम् इत्युक्ते महत् अहङ्कारः इत्यादि तत्त्वानि भवन्ति खलु कार्यतत्त्वानि तानि उपलभ्य महदादीनि कार्याणि अन्यसंसर्गवत् कारणजन्यानि इत्युक्ते सत्त्वरजस्तमो गुणजन्यानि इति लभ्यते तेषाम् अन्यसंसर्गेणैव सत्त्वगुणस्य रजस्संसर्गेणैव कार्यजनकत्वम् इत्येवं रीत्या अन्यसंसर्गेण कार्यजनकानि कारणानि लभ्यन्ते ब्रह्म तु न तथा तस्मात् अनेन अनुमानेन ब्रह्म न सिद्ध्यति तस्मात् ब्रह्मजगत्कारणं न अद्वितीयत्वादेव अन्यसंसर्गः नास्ति वास्तवसंसर्गो नास्ति खलु अन्येन सह अत्यन्तभिन्नं च वस्तु नास्ति तस्य परिमितत्वं परिच्छिन्नत्वमेव सिद्ध्यन्ति एकस्मिन् संसर्गासम्भवात् न ब्रह्मसिद्धिः इति सांख्यस्य भावः किमिदं परिमितत्वं पृच्छति पश्यामः तदेव निर्णयो भवति किमिदं परिमितत्वं न तावद् देशतः पक्षान्तर्गत आकाशे तस्य अभावेन भागासिद्धेः नापि कालतः परिच्छेदः सांख्यैः कालस्य अनङ्गीकारात् 25 तत्त्वेषु कालो नास्ति ज्ञायते वा कालस्य पृथक् तत्त्वमिति परिगणनं नास्ति कालस्य अनङ्गीकारात् अविद्यागुणसंसर्गेण सिद्धसाधनाच्च अस्माकं मतेपि सिद्धसाधनं भवति ब्रह्मण एव कारणत्वं सिद्ध्यति अनेन अनुमानेन अविद्यासंसर्गेण ब्रह्म कार्यं जनयति इत्यस्तु अन्यसंसर्गेण कार्यजनकत्वम् इत्येव खलु भवता साध्यं निर्दिष्टं ममापि सम्यगेव ब्रह्म अविद्यासंसर्गेणैव प्रपञ्चं जनयति इति मयापि इदं साध्यं ब्रह्मपक्षेपि योजयितुं शक्यते इति कृत्वा मम सिद्धसाधनं सिद्धसाधनं चेत् अर्थान्तरमपि भवति अस्माकं सिद्धमिति कृत्वा तस्य सिद्धसाधनमिति तस्यैव खलु सिद्धसाधनं दोषः तस्य भवति सांख्यस्य अनुमाने भवति सिद्धसाधनम् इति शब्दस्य सिद्धसाधकत्वम् इत्यर्थः सिद्धं साधनं येन हेतुना सिद्धं परं प्रति परस्य न सिद्धं तदेव खलु साधनीयं परस्य न सिद्धं परं प्रति विवादे परार्थानुमानमेव खलु उपयुज्यते परं प्रति
स्वार्थानुमानम् अत्र न विवक्षितं। शिशाधैषया तु शिशाधैषायाः उत्तेजकत्वं स्वार्थानुमाने एव, परार्थानुमाने तु न भवति। कुतः परस्य शिशादेशः अपेक्षते उत्तेजनाय? परस्य शिशादेशः न भवति। परमते स्थितस्य शिशादेशः भवति वा? जगत् मिथ्या इति मया माध्वान् प्रति अनुमानप्रयोगः क्रियते, तस्य शिशादेशः भवति वा? एतत् न सिद्ध्यतु इति खलु तस्य इच्छा भवति, अतः तस्य उपयोगो नास्ति। तर्हि सिद्धसाधनम् अविद्यागुणसंसर्गेण सिद्धसाधनाच्च नापि वस्तुतः परिच्छेदः। परिमितत्वं नाम वस्तुकृतपरिच्छेदः। ज्ञायते खलु वस्तुकृतपरिच्छेदः। सत्त्वादीनां परस्परं भिन्नत्वे सत्यपि साध्याभावेन व्यभिचारित्वात् इत्याह। वस्तुगत्या वस्तुकृतपरिच्छेदः एव तेन विवक्षितः। वस्तुकृतपरिच्छेदो नाम सत्त्वं तावदेव, अयमेव वस्तुकृतपरिच्छेदः। वस्तुन्तरं वर्तते चेत् तेन अयं परिच्छिन्नो भवति, तावदेव। तर्हि इदानीं किं जातं? वस्तुन्तरम् अवश्यम् अङ्गीकर्तव्यं भवति। सत्त्वादीनां तेन साङ्ख्यः खण्डितो वा? नापि वस्तुतः परिच्छेदः। सत्त्वादीनां परस्परं भिन्नत्वे सत्यपि सत्त्वादीनां परस्परं भिन्नत्वे सत्यपि साध्याभावेन व्यभिचारित्वात्। पश्यतु, सत्त्वादीनाम् इदानीं परस्परसंसृष्टानां कार्यजनकत्वं वक्तव्यं खलु। तर्हि सत्त्वं रजस्तमः इति गुणत्रयं वक्तव्यं, पदार्थत्रयं वक्तव्यं। परस्पर भिन्नत्वं वक्तव्यं खलु। यदा सत्त्वादीनां परस्परं भिन्नत्वम् उच्यते तर्हि वस्तुकृतपरिच्छेदः तेषाम् आगतः। वस्तुकृतपरिच्छेदः यत्र अस्ति तत्र परस्परसंसर्गवत् कार्यजनकत्वम् अनुमातव्यं। घटादयस्तु परिच्छिन्नाः, तेन परस्परसंसर्गवत् घटादयस्तु परिच्छिन्नाः, घटादयः परस्परसंसर्गवत् कारणजन्याः इति खलु अनुमानं कृतं। नैयायिकस्य सम्यक् सङ्गच्छते। घटादयः परिमितत्वात् इत्यनुमानं। कारणजन्याः एवमेव। परिमितत्वं नाम किमिति विचार्यमाणमस्ति। एवं वस्तुपरिच्छेदः इति वक्तव्यं। तर्हि वस्तुन्तरसत्त्वेन वस्तुपरिच्छेदो भवति। वस्तुन्तरसम्बद्धत्वमात्रेण वस्तुपरिच्छेदः जायते। तर्हि किं जायते? सत्त्वरजस्तमो गुणानामपि सत्त्वगुणः रजोगुणसम्बद्धः, रजोगुणस्तु सत्त्वगुणसम्बद्धः। तर्हि तेषां प्रत्येकं त्रयाणामपि परिमितत्वम् आगतं, वस्तुपरिच्छिन्नत्वम् आगतम् इति कृत्वा तत्रापि इदं साध्यं सिद्ध्यति। किं साध्यं? परस्परसंसर्गवत् कारणजन्यत्वं। तर्हि तव मतहानिः। सत्त्वरजस्तमो गुणानामपि सत्त्वादीनां परस्परं भिन्नत्वे सत्यपि साध्याभावेन व्यभिचारित्वात्। सत्त्वरजस्तमो गुणेषु परस्परं रूपं परिमितत्वं वर्तते, परन्तु भवता यन्निर्दिष्टं साध्यं तन्नास्ति। किं साध्यं भवता निर्दिष्टं? परस्परसंसर्गवत् कारणजन्यत्वं तदस्ति वा? व्यभिचारः तर्हि। सत्त्वरजस्तमो गुणानाम् अचेतनप्रधानस्वरूपत्वात् तत् अन्यकारणजन्यत्वं नास्ति, न पक्षीकृतं। सत्त्वरजस्तमो गुणाः पुनः अनुमानम् अनन्तरं पश्यतु, मया तु व्याख्यातमस्ति इदानीं। सत्त्वादीनां परस्परं भिन्नत्वे सत्यपि साध्याभावेन व्यभिचारित्वात्। परस्परं भिन्नत्वरूपं परिमितत्वमस्ति, हेतुरस्ति, साध्यं नास्ति, परस्परसंसर्गवत् कारणजन्यत्वं नास्ति, स्पष्टो व्यभिचारः। एवम् आम्, अचेतनप्रधानम् अन्तर्भाव्य एव। यतः सत्त्वरजस्तमो गुणाः इत्युक्ते अचेतनप्रधानमित्येव। परन्तु सत्त्वरजस्तमो गुणाः इति स्वीकृत्य वक्तव्यम्। अचेतनप्रधानं नाम एकमेव इति वदेत्।
अतः सत्त्वगुणः रजोगुणः तमोगुणः एते त्रयः तेषाम् अनादित्वं वक्तव्यं तन्न स्यात् इदमेव उक्तं परिमितत्वाविशेषात् भाष्यं कथमस्ति परिमितानां भेदानां मूल अंकुरादीनां संसर्गपूर्वकत्वं दृष्ट्वा बाह्याध्यात्मिकानां भेदानां परिमितत्वात् संसर्गपूर्वकत्वम् अनुमिमानस्य यः अनुमानम् एवं करोति तस्य सत्त्वरजस्तमसामपि संसर्गपूर्वकत्वप्रसङ्गः संसर्गपूर्वककारणजन्यत्वप्रसङ्गः परिमितत्वाविशेषात् कार्यकारणभावस्तु प्रेक्षापूर्वकनिर्मितानां शयन आसनादीनां दृष्टः इति न कार्यकारणभावात् बाह्याध्यात्मिकानां भेदानाम् अचेतनपूर्वकत्वं शक्यं कल्पयितुं लोके एते सर्वे चेतनकारणपूर्वकाः एव दृष्टाः न तु केवल अचेतनजन्याः इति कृत्वा अत्रापि चेतनकारणकत्वमेव कल्पयितुं युक्तम् इति प्रेक्षापूर्वकनिर्मितानां शयनासनादीनां दृष्टाः प्रेक्षावद्भिः बुद्धिमद्भिः कृताः उपयोगविशेषं मनसि निधाय कृताः पदार्थाः अस्माभिरुपयुज्यन्ते अन्यथा उपयोगो न स्यात् इति प्रेक्षापूर्वकनिर्मितानां शयन आसनादीनां कार्यकारणभावस्तु दृष्टः प्रेक्षापूर्वकनिर्मितानामेव कार्यकारणभावो दृष्टः न तु स्वयमेव परिणतानाम् इति न तत्र कार्यकारणभावात् बाह्याध्यात्मिकानां भेदानाम् अचेतनपूर्वकत्वं शक्यं कल्पयितुम् अतः अचेतनपूर्वकत्वम् एतेषां कल्पयितुं केवल अचेतनपूर्वकत्वं कल्पयितुं न शक्यते अचेतनस्य काचित् अपेक्षा अस्ति चेतनस्यापि अपेक्षा अस्ति तत्र चेतनापेक्षां किमर्थं न अङ्गीकरोषि इति प्रश्नः तावदेव प्रवृत्तेश्च एवं प्रेक्षा नाम बुद्धिः प्रकृष्टा ईक्षा प्रेक्षा बुद्धिः इत्येव प्रतीक्षा इत्यर्थः नास्ति कुत्र प्रेक्षापूर्वकनिर्मितानामेव कार्यकारणभावो दृष्टः प्रेक्षां विना विशिष्य भोगोपयोगी कोऽपि पदार्थः निर्मीयमाणो न दृश्यते भोगविशेषोपयोगी कश्चित् पदार्थः प्रेक्षां विना उत्पद्यमानो नैव दृश्यते तर्हि कस्यचित् पुरुषस्य प्रेक्षा तत्र अस्ति बुद्धिः प्रवर्तते इति नो चेत् तथा न भवति इति दृश्यते अतः प्रवृत्तेश्च आस्तां तावदीयं रचना तत्सिद्ध्यर्था या प्रवृत्तिः साम्यावस्थानात् प्रच्युतिः अद्य इदं न आरभ्यते विस्तरेण दीर्घं वर्तते भाष्यम् अद्य समापयामः।